दशकं 97। नारायणाखिलगुरु भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः। त्रैगुण्याद् भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वक्षेत्रत्वन्निषेवात् इतु यतिह पुनः स्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मांशुसिद्धो भवेयम्। त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्वदर्थं त्वद्भक्तैः सेव्यमानानपि चरितचरा नाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादेष्वपि च सममतेर्मुच्यमानावमान स्पर्धासूयादिदोष सततमखिलभूतेषु सम्पूजये त्वाम्। त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं क्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयं। त्वद्धर्मस्यास्य धावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं। मार्कण्डेयो हि पूर्वं घनकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव बडनिवहैर्द्रावयामास मृत्युम्। मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्टभद्रा तीरे निन्ये तपस्यन् अतुलसुखरतेः षट्तुमन्वन्तराणि। देवेन्द्र सप्तमस्थं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमानैर्न तु पुनरशकत् त्वज्जनं निर्जयेत् कः। प्रीत्या नारायणाख्यस्त्वमत नरसक प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमान स तु विविधवरैर्लोभितो नानुमेने। द्रष्टुं मायां त्वदीयां किल पुनरवृणोत् भक्तितृप्तान्तरात्मा मायादुकानभिज्ञ तदपि मृगयते नूनमाश्चर्यहेतोः। या ते त्वय्याशुवाता कुलजलधगलतोयपूर्णातिघूर्णत् सप्तार्णोराशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः। दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालं त्वामे श्यामलाङ्गं वदनसरसिजन् यस्तपादाङ्गुलीकम्। दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगत स्रष्टुकामो मुनीन्द्र श्वासेनान्तर्निविष्ट पुनरिह सकलं दृष्टवान् विष्टपौघं। भूयोपेश्वासवातैर्बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत्। गौर्या सार्धं तदग्रे पुनरभिदतगत स्वप्रियप्रेक्षणार्थी सिद्धानेवास्य दत्त्वा स्वयमयमजरां ऋत्युताधीङ्गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मान् मूर्ते त्रय्यात्मकस्वं ननु सकलनियन् तेति सुव्यक्तमासीत्। त्र्यंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिरान्यूर्ध्वमूर्ध्वं देव्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः। तत्र त्वं कारणाम्बेस्यपि पशुपकुलेशुद्धसत्त्वैकरूपी सचेद्ब्रह्मा त्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।